ॐ सावित्राय नमः। ॐ सरस्वत्यै नमः। ॐ भूर्भुवः स्वः दशविदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः दशविदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न भैया, आपका फेस नहीं आ रहा। प्रचोदयात्। ॐ भूर्भुवः भैया, स्वादिशविदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ पवितां परमां पवित्रां प्रजापतिरा सहजां पुरस्तायो समग्रां प्रतिमोक्षशुभ्रां जग्नु पवितां परमासुतेजः जग्नो पविता उपयादयामहि नमः। दादी जंखा लगा दिया। ये क्या हुआ? आ जाओ साथ में आ जाओ। गन्धद्वारां दुराधर्षां धृतवुष्णां करीष्वणे ईश्वरीं सर्वभूतानां तामिहोपहे श्रियं मा ब्रह्मा ब्रह्मणो ब्रह्मवयसे जयत राजे राजन्यः एकाभ्यो। ओम श्री में ब्रह्मचारी जी को मोली बांधे येन बंधुवली राजा दानविंदो महाबल तेन त्वां सुभद्रामि रक्षे मा चरमाचरः ब्रह्मचारिणे।